ह्रां ह्रीं ह्रौं ससूर्याय नमः। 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 जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम्। ह्रां ह्रीं ह्रौं ससूर्याय नमः। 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 जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम्। ह्रां ह्रीं ह्रौं ससूर्याय नमः। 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 जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम्। ह्रां ह्रीं ह्रौं ससूर्याय नमः। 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 जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम्। ह्रां ह्रीं ह्रौं ससूर्याय नमः। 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 जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम्।
सूर्याय